सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। त्रयोदशं दशकं चतुर्थः श्लोकः। गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदो नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता రణాలోకౌత్సుక్యాన్మిలతి సురసంఘే ద్రుతమముం నిరుంధ్యాః సంధ్యాతః ప్రథమమితి ధాత్రా జగదిషే. పదచ్ఛేదః. గదాపాణౌ దైత్యే త్వం అపి హి గృహీతోన్నతగదః నియుద్ధేన క్రీడన్ ఘటఘటరవోద్ఘుష్టవియతా రణాలోకౌత్సుక్యాత్ మిలతి సురసంఘే ద్రుతం అముం నిరుంధ్యాః సంధ్యాతః ప్రథమం ఇతి ధాత్రా జగదిషే. అన్వయ. దైత్యే గదాపాణౌ సతి త్వమపి గృహీతోన్నతగదః ఘటఘటరవోద్ఘుష్టవియతా నియుద్ధేన క్రీడన్ హి రణాలోకౌత్సుక్యాత్ సురసంఘే మిలతి సతి ద్రుతం సంధ్యాతః ప్రథమం అముం నిరుంధ్యాః ఇతి ధాత్రా జగదిషే. ఏతదారభ్య చతుర్భిః శ్లోకైః శ్రీవరాహమూర్తేః హిరణ్యాక్షస్య చ యుద్ధం వర్ణితం. దైత్యే గదాపాణౌ సతి. దైత్యే హిరణ్యాక్షే గదాపాణౌ సతి. గదా పాణౌ యస్య తస్మిన్. అర్థాత్ దైత్యే గదాం గృహీతవతి సతి. యదా సహ దైత్యః యుద్ధార్థం గదాం గృహీతవాన్ తదా దైత్యే యుయుత్సతి సతి. త్వమపి భగవానపి శ్రీవరాహమూర్తిరపి గృహీతోన్నత గదః. గృహీతా ఉన్నతా గదా येन सह स्मृतमात्रेव कराम्बुजं प्राप्ता धृता उन्नता महती गदा येन सह गृहीत उन्नत गदः. भगवतः गदायाः नाम कौमोदकी इति वयं जानीमः. त्वमपि गृहीतोन्नत गदः घटघटरवोद्घुष्टवियता नियुद्धेन क्रीडन् हि. घटघटरवोद्घुष्टवियता. घटघटरवेण उद्घुष्टं वियत् यस्य तेन. घटघट इति गदाघातशब्दस्य अनुकरणं. परस्पर गदाघातजनितेन उत्पन्नेन घटघट इत्येव शब्दविशेषेण उच्चैः शब्दायमानं वियत् अम्बरं यस्मिन् युद्धे तेन. शब्दायमानम् अंडकटाः कुहरं यस्मिन् तेन नियुद्धेन द्वन्द्वयुद्धेन क्रीडन् हि. अनेन अयं नियुद्धः क्रीडा एव इति भगवतः जयः सूचितः. भगवतः अनायासः ध्वन्यते. क्रीडन् हि. ರಣಾಲೋಕೌತ್ಸುಕ್ಯಾತ್ ಸುರಸಂಘೆ ಮಿಲತಿ ಸತಿ. ರಣಸ್ಯ ಯುದ್ಧಸ್ಯ ಆಲೋಕಃ ದರ್ಶನಂ ತತ್ರ ಔತ್ಸುಕ್ಯಾತ್. ಯುದ್ಧದರ್ಶನೆ ತಾತ್ಪರ್ಯಾತಿಶಯಾತ್ ಕೌತುಕಾತಿಶಯಾತ್. भगवतः वराहमूर्तेः पराक्रम दर्शन कौतुकातिशयात् सुरसंघे मिलति सति. सुराणां संघे देवसमूहे मिलति. अहमहमिकया संगतवति सति. ससम्मर्दं स्थितवति सति. द्वयोः युद्धं द्रष्टुं सुरसंघे मिलति सति. द्रुतं संध्यातः प्रथमम् अमुं निरुन्ध्याः इति धात्रा जगदिषे. धातुः वचनं किम् आसीत्? द्रुतं संध्यातः प्रथमम् अमुं निरुन्ध्याः इति. द्रुतं कालविलम्बं विना संध्यातः प्रथमं संध्याकालात् पूर्वम् अमुं अमुं हिरण्याक्षं सुराधमम्. अदस् शब्दस्य
द्वितीया विभक्तौ एकवचने रूपम् एतं हिरण्याक्षं निरुन्ध्याः त्वं निरुन्ध्याः हन्याः निगृहाण नीपूर्वकात् रुधिरावरणे इत्यस्मात् प्रार्थनायां लिङ्लकारे परस्मैपदे मध्यमपुरुष एकवचनम् त्वं निरुन्ध्याः अन्यथा अयम् असुरः सन्ध्यायाम् अन्तर्हितः भविष्यति रात्रिकाले असुराणां शक्तिः वर्धते इति भावः इति अनेन प्रकारेण धात्रा जगदिशे धात्रा ब्रह्मणा ब्रह्मदेवेन जगदिशे ऊचिषे विज्ञापितः जगदिशे इत्यत्र गद् व्यक्तायां वाचि इत्यस्मात् कर्मणि लिट् लकारे आत्मनेपदे मध्यमपुरुष एकवचनं रूपं धात्रा त्वं जगदिशे धाता त्वां जगाद इति कर्तरि भागवते तृतीये स्कन्धे 18 अध्याये उच्यते मायया गृहीतवाराहतनोः यज्ञमूर्तेः हरेः दैत्यस्य हिरण्याक्षस्य च युद्धं दिदृक्षुः स्वराट् ब्रह्मा मरीच्यादिभिः ऋषिभिः सह तत्र आगात् दुर्मदं निर्भयं प्रतीकारतत्परम् असह्यविक्रमं च हिरण्याक्षं विलोक्य ब्रह्मदेवः आदिसूकरं नारायणं जगाद न यावदेष वर्धेत स्वां वेलां प्राप्य दारुणः स्वां देव मायामास्थाय तावज्जह्यमुम् अच्युत एषा घोरतमा सन्ध्या लोकच्छम्बट्करी प्रभो उपसर्पति सर्वात्मन् सुराणां जयमावह इति हे अच्युत दारुणः एषः दैत्यः स्वां वेलां स्वबलकरीं सन्ध्यां वेलां प्राप्य न यावद्वर्धेत तावदेव ततः पूर्वमेव मायामास्थाय स्वकीय योगमायाबलम् आश्रित्य अघं पापरूपमेनं जहि हे प्रभो लोकप्रतिकूला घोरतमा एषा सन्ध्या उपसर्पति अतः हे सर्वात्मन् सुराणां जयम् आशु सम्पादय अधुना अभिजित् नाम मुहूर्तः अस्ति देवानां शुभमुहूर्तः अतः अस्माकं हिताय दुस्तरं तम् असुरं संहर इति भगवान् प्रहस्य विरिञ्चस्य तद्वचः प्रेमसूचकेन कटाक्षेण गृहीतवान् हिरण्याक्षे युद्धाय गदां गृहीतवती सति श्रीवराहमूर्तिरपि उन्नतां गदां गृह्णन् घट घट इत्येवं शब्दविशेषेण उच्चैः शब्दायमाननभसा द्वन्द्वयुद्धेन क्रीडन् हि तदा युद्धदर्शनौत्सुक्यात् देवसमूहे मिलति सति अमुं हिरण्याक्षं सन्ध्याकालात् पूर्वं हन्याः इति ब्रह्मा भगवन्तं प्रार्थितवान् गदापाणौ दैत्ये त्वमपि हि गृहीत उन्नतगदो नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यान्मिलति सुरसङ्घे द्रुतममुं निरुन्ध्याः सन्ध्यातः प्रथममिति धात्रा जगदिशे ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः।